महत्वमु अनु रेडव दशकं सूर्यस्पर्धि किरीटमूर्ध्वतिलक प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल दीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कितश्रीमद्बाहुचतुष्कसङ्गतगद शङ्कारिपङ्केरुहं काञ्चित् काञ्चन आलम्बेविमलाम्बुजद्युतिपदां मूर्तिं तवार्तिश्चिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्ताधृङ् मधुरात्मकं तव वपुः सम्प्राप्य सा देवी परमौत्सुका चिरतरं नास्ते स्वभक्तेश्यपि तेनास्याबत कष्टमच्युतविभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयाद चापलबल चापल्यवार्तोऽदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्तिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयिता प्रस्तावदत्तादरा एवं न वसुधा निष्यन्दसन्दोहन त्वद्रूपं परिचिद्रसाय नमयं, चेतोहरं शृण्वतां सद्य प्रेरयते मतिं मदयते रोमाचयत्यङ्गकं व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमोचोद्भवैः एवं हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयाद् पुरुषोत्तमतरो योगीश्वरैर्गीयते सौन्दर्ये करसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलं यदोपनिषद ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटला नाश्चर्य बोधे भक्तिफते तवाप्युचितता मां यान्ति किं तावता क्लिष्ट्वा तर्कपते परं तव वपुर्ब्रह्माख्यमन्ये पुनः चिताद्र त्वमृते विचित्य बहुभिसिद्ध्यन्ति जन्मान्तरैः त्वद्भक्ति तिस्तु कथारसामृतझरि निर्मज्जनेन स्वयं सिद्ध्यन्ती विमलप्रबोदपदवीमक्लेशतस्त्वन्वती सद्यसिद्धिकरी जय त्वयि विभो सैवास्तु मे त्वत्पदप्रेम द्रुततरं वातालयाधीश्वर भगवद्ूपभक्तिमहत्त्वमु अनु रडव दशकं समाप्तं नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मीनारायण नारायण गोविन्द